श्रीमद् वाल्मीकि रामायणम् अयोध्याकाण्डम् अष्टादशः सर्गः। प्राप्तो रामः पित्रोश्चरणावभिवाद्य करुणावचनादि वचनादिभिर् अनुमिता पितृशोस्त कारणं जिज्ञासुः सम्भावनार्ह हेतून् अपन्यस्य उपन्यस्य पितुर वैक्लव्य कारणं कैकेय्यै पप्रच्छ। मह्यम आश्रितं वरं त्वदभिप्राय अभिप्रायत्वात्वां वक्तुम अशक्नुवन् अयं विवशोतः शुभम अशुभं वा सद्यः कर्तासि चेदहं ते वच्मीति वदन्तीं कैकेयीं सद्योहं तत्कर्ता शीघ्रं निवेद्यतामिति रामो अब्रवीत्। कैकेय्यपि देवासुर संग्राम वृत्तं प्रस्तुत्य पूर्वं पित्रा ते वितीर्णौ वरौ मया वन निर्वासन भरताभिषेक रूपेण वृतावतो वियोग एव ते पितुर वैक्लव्य हेतुर इत्यावधि अवादीत्। सददशासने रामो विषण्णं पितरं शुभे कैकेय्या सहितं दीनं मुखेन परिशुष्यता। पितुश्चरणौ पूर्वम् अभिवाद्य विनीतवत् ततो ववन्दे चरणौ कैकेय्यासु समाहितः। रामेत्युक्त्वा तु वचनं भाष्यपर्याकुलेक्षणा कुलेक्षणः शशाक नृपतिर्दीनो नेक्षितुं नाभिभाषितुं तदपूर्वं नरपुत्र पते दृष्ट्वा रूपं भयावहं। रामोऽपि भयमापन्नः पदा स्पृष्ट स्पृष्ट्वेव पन्नगम् इन्द्रियैरप्रहृष्टैस्तं शोकसन्तापकर्षितं निःश्वसन्तं महाराजं व्यथिताकुलचेतसम्। ऊर्मिमालिनमक्षोभ्यं क्षुभ्यन्तमिव सागरम् अपप्लुतमिवाधित्यम् उक्ता नृप मृषिं यथा अचिन्त्यकल्पं नृपतेस्तं शोकमुपधारयन् बभूव संरन्धतरः समुद्र इव पर्वणि। चिन्तयामास चतुरो रामपितृहिते रतः किं स्विदद्यैव नृपतिर् न मां प्रत्यभिनन्दति अन्यदा मां पिता दृष्ट्वा कुपितोऽपि प्रसीदति। तस्य मामद्य सम्प्रेक्ष्य किमायासः प्रवर्तते सदीनैव शोकार्तौ विषण्णवदन द्युतिः। कैकेयीम् अभिवाद्यैव रामो वचनमब्रवीत् कच्चिन् मया अज्ञानादेन मे पिता कुपितस्तन्ममाचक्ष्व त्वमेवैनं प्रसादय। अप्रसन्नमनाः किं नु सदा मां प्रतिवत्सलः विषण्णवदनो दीनः सदा मां प्रतिभाषते। शारीरो मानसो वापि कच्चिदेनन्न बाधते सन्तापो वाभितापो वा दुर्लभं हि सदा सुखम्। कच्चिन्न किञ्चिद् भरते कुमारे प्रियदर्शने शत्रुघ्नो वा महासत्त्वे मातनां वा ममाशुभम्। अतोषयन् महाराजम् अकुर्वन् वा पितुर्वचः मुहूर्तमपि नेच्छेयम्
जीवितुं कुपिते नृपे यतो मूलं नरः पश्येत् प्रादुर्भावमिहात्मनः कथं तस्मिन्न वर्तेत प्रत्यक्षे सति दैवते कच्चित्ते परुषं किञ्चिदभिमानय अभिमानात् पिता मम उक्तो भवत्या रोषेण येनास्य लुलितं मनः एतदा चक्ष्व मे देवी तत्त्वेन परिपृच्छतः किन्निमित्तम् अपूर्वोऽयं विकारो मनुजाधिपे एवमुक्ता तु कैकेयी राघवेन महात्मना उवाचेदं मुनिर्लज्जा दृष्टमात्महितं वचः न राजा कुपितो राम व्यसनं नास्य किञ्चन किञ्चिन्मनोगतं त्वस्य त्वद्भयान्नानुभाषते प्रियं त्वामप्रियं वक्तुं वाणी नास्य प्रवर्तते तदवश्यं त्वया कार्यं यदनेनाश्रुतं मम एष मह्यं वरं दत्त्वा पुरा मामभिपूज्य च सपश्चात्तप्यते राजा यतान्यः प्राकृतस्तथा अतिसृज्य ददानीति वरं मम विशाम्पतिः स निरर्थं गतजले सेतुं बन्धितुमिच्छति धर्ममूलमिदं राम विदितं च समामपि सतामपि धर्ममूलमिदं राम विदितं च सतामपि तत्सत्यं न त्यजेत् राजा कुपितस्त्वत्कृते यथा यदि तद्वक्ष्यते राजा शुभं वा यदि वा शुभं करिष्यसि ततः सर्वम् आख्यास्यामि पुनस्त्वहम् यदि त्वभिहितं राज्ञा त्वयि तन्न विपस्थ्यते ततोऽहम् अभिधास्यामि न ह्येष त्वयि वक्ष्यति एतत्तु वचनं श्रुत्वा कैकेय्या समुदाहृतम् उवाच व्यतितो रामस्तां देवीं नृपसन्निधौ अहो धिन्नार्हसे देवी वक्तुं मामीदृशं वचः अहं हि वचनात् राज्ञः पतेयमपि पावके भक्षयेयं विषं तीक्ष्णम् पथेयमपि चार्णवे वियुक्तो गुरुणा पित्रा नृपेण च हितेन च तद्ब्रूहि वचनं देवी राज्ञो यदभिकाङ्क्षितं करिष्ये प्रतिजाने च रामो द्विर्नाभिभाषते तमाजवसमायुक्तम् अनार्या सत्यवादिनम् उवाच रामं कैकेयी वचनं भृशदारुणम् पुरा देवासुरे युद्धे पित्रा ते मम राघव रक्षितेन वरौ दत्तौ सशल्येन महारणे तत्र मे याचितो राजा भरतस्याभिषेचनं गमनं दण्डकारण्ये तव चाध्यैव राघव यदि सत्यप्रतिज्ञं त्वं पितरं कर्तुमिच्छसि आत्मानं च नरश्रेष्ठ मम वाक्यमिदं शृणु सन्निदेशेऽपि तुस्तिष्ठ यथानेन प्रतिश्रुतं त्वयारण्यं प्रवेष्टव्यं नववर्षाणि पञ्च च भरतश्चाभिषिच्येत यदेतदभिषेचनं त्वदर्थे विहितं राज्ञा तेन सर्वेण राघव सप्त च वर्षाणि दण्डकारण्यमाश्रितः अभिषेकमिदं त्यक्त्वा जटाचीरधरो भव भरतः कोसलपते प्रशास्तु वसुधामिमां नानारत्नसमाकीर्णां स्वाजीरथ सङ्कुलाम् एतेन त्वां नरेन्द्रोऽयं कारुण्येन समाप्लुतः शोकैः संक्लिष्ट
वदनो न शक्नोति निरीक्षितुम्। एतत् कुरु नरेन्द्रस्य वचनं रघुनन्दन सत्येन महता राम तारयस्व नरेश्वरम् इतीव तस्यां परुषं वदन्त्यां न चैव राम प्रविवेशशोकम्। प्रविव्यथे चापि महानुभावो राजा च पुत्रव्यसनाभिस्तप्तः। इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे अष्टादशः सर्गः।